प्राचीनकाले दण्डकारण्य नाम्नी एकस्मिन् अतिघने दुर्गमे च वने नानाप्रकारकः वन्यजीवः वसन्ति स्म। तस्मिन्नेव अरण्ये दीर्घराव नामकः कश्चित् शृगालः निवसति स्म। सः अतिशठः आसीत्, किन्तु तस्य सर्वतो महान् दुर्गुणः आसीत् तस्य अपरिमितः लोभः। सः यत्किमपि पश्यति स्म तत् प्राप्तुं सञ्चयितुं च लालसा तस्य मनसि जागर्ति स्म। मनुष्यः वा पशुः, लोभस्य विषये नीतिशास्त्रस्य एतत् कथनं सदैव सत्यं सिद्ध्यति। लोभात् क्रोधः प्रभवति, लोभात् कामः प्रजायते, लोभान् मोहश्च नाशश्च, लोभः पापस्य कारणम्। अर्थात लोभ से ही क्रोध उत्पन्न होता है, लोभ से ही अनुचित इच्छाएं जन्म लेती है, लोभ से ही मोह और अंततः विनाश होता है। निस्संदेह लोभ ही सभी पापों का मूल कारण है। एकदा दीर्घरावः शृगालः आहारस्य अन्वेषणाय वने भ्रमणासीत्। तदैव तस्य दृष्टिः एकस्मिन् अद्भुते भयानके च दृश्ये पतिता। तत्र भूमौ 3 शवानि पतितानि आसन्। एकः व्राधः, एकः महावराहः, एकः कृष्णसर्पः च। एतत् अभवत् यत् व्याधेन स्वधनुषा तस्मिन् महावराहे विषलिप्तं शरं प्रक्षिप्तमासीत्। क्रुद्धः आहतः च वराहः मरणात् पूर्वं व्याधेन उपरि तादृशं भयङ्करं प्रहारं कृतवान् यत् व्याधस्यापि प्राणाः उत्क्रान्तः। अस्मिन् प्राणघातके सङ्घर्षे तत्र गच्छन् कश्चित् सर्पः अपि तयोः पादाक्रान्तः मृतः। एतावन्तं विशालं भोजनम् एकदैव दृष्ट्वा दीर्घरावस्य शृगालस्य नेत्रे विस्फारिते अभवताम्। सः आनन्देन उत्पतितः चिन्तितवान् च, अहो, अद्य तु दैवेन अयाचितमेव मयि कृपा कृता। एतावता भोजनेन तु मम बहुमासान् यावत् व्यवस्था अभवत्। दीर्घरावः शृगालः भोजनस्य उपभोगं कर्तव्यमासीत्, किन्तु तस्य लोभः जागृतः। तथापि नीतिशास्त्रे उक्तमपि अस्ति, उपार्जितानां वित्तानां त्यागः एव हि रक्षणम्, तडागोदरसंस्थानां परिवाहः इवाम्भसाम्। अर्थात अर्जित किए गए धन या भोजन का उपभोग और दान करना ही उसकी सबसे अच्छी रक्षा है। ठीक उसी प्रकार जैसे किसी तालाब के पानी को स्वच्छ बनाए रखने के लिए उसमें से थोड़ा पानी बाहर बहने देना आवश्यक होता है, अन्यथा जल सड़ जाता है। किन्तु अतिलोभी दीर्घरावः गणनां कर्तुमारब्धवान्। एषः विशालः वराहः मम मासद्वयस्य भोजनमस्ति, एषः व्याधः एकमासं यावत् मम उपयोगाय भविष्यति, एषः सर्पः मम दिनद्वयस्य क्षुधां शमयिष्यति, अतः एतत् सर्वं स्वादिष्टं मांसम् अद्य न खादिष्यामि, एतत् भविष्यदर्थं सुरक्षितं स्थापयिष्यामि। तदैव तस्य दृष्टिः व्याधस्य तस्मिन् धनुषि पतिता, यस्य मौर्वी पशूनां शुष्कस्नायुभिः चर्मणा च निर्मिता आसीत्। शृगालः चिन्तितवान्, अद्याहं स्वदिनस्य आरम्भम् एतया शुष्कया कठोरया मौर्व्या कृत्वा खादिष्यामि, येन मम स्वादिष्टं मांसं सुरक्षितं भवेत्। शृगालस्य एतस्मिन् मूर्खतापूर्णम् अत्यधिकलोभी च निर्णयं दृष्ट्वा हितोपदेशे उक्तमती अस्ति, सञ्चयः सर्वदा कार्यो नातिसञ्चया उच्यते, अतिसञ्चयशीलोऽयमयं धनुषा जम्बुकः हतः। अर्थात भविष्य के लिए बचत करना सदैव उचित है, परंतु अति संचय करना सर्वथा अनुचित है। देखो कैसे अत्यधिक संचय के लोभ में पड़ा यह सियार अब धनुष के द्वारा मारा जाएगा। शृगालः यथा एव स्वदन्ते हि तस्य धनुषः कठोराम् अतिशय निबद्धां मौर्व्या चर्वितुम् आरब्धवान्। एकं भयङ्करा घटना अभवत्। मौर्व्या छेदनेनैव यत् धनुषम् इदानीं यावत् मुदितमासीत् तत् तीव्रझट्केन सरलम् अभवत्। तस्य धनुषः तीक्ष्णम् अग्रम् एतादृश्या भयङ्करगत्या उत्पतितं यत्तत् सीधे दीर्घरावस्य शृगालस्य हनुं विदार्य तस्य मस्तिष्के प्रविष्टम्। एकक्षणं पूर्वं यः शृगालः बहुमासान् यावत् दावतम् उड्डयितुं स्वप्नान् पश्यन्नासीत्, सः स्वलोभकारणादेव परस्मिन् क्षणे प्राणान् त्यक्त्वा तस्यामेव भूमौ पतितः। अस्याः कथायाः वयं शिक्षां प्राप्नुमः यत् सुजीर्णमन्नं सुविचक्षणः सुतः, सुशासिता स्त्री नृपतिः सुसेवितः, सुचिन्त्य चोक्तं सुविचार्य यत्कृतं, सुदीर्घकाले अपि न याति विक्रियाम्। अर्थात अच्छी तरह पचा हुआ अन्न, अत्यंत समझदार पुत्र, सुसंस्कृत पत्नी, भली भांति सेवा किया गया राजा, अच्छी तरह सोच समझकर बोली गई बात और गहराई से विचार करके किया गया कार्य, ये लंबे समय तक कभी विनाश या पतन का कारण नहीं बनते। दीर्घराव सियार ने बिना विचारे केवल लालच में अंधा होकर कार्य किया, जो उसकी मृत्यु का कारण बना।
यतः आवश्यकता की अधिक लोभः सर्वदा विनाशम् आमन्त्रिति। अतः यस्यास्माकं हस्ते अस्ति प्रथमं तस्य आनन्दः उपभोगः च कर्तव्यं, न तु केवलं भविष्यदर्थं सञ्चयस्य अन्धधावने जीवनं नष्टं कर्तव्यम्। यदि भवद्भ्यः एषा कथा रोचते तर्हि कृपया अस्मदकं यूट्यूब चैनलं @mmv3466 लैक्, सब्स्क्रैब्, सहभागं च कुर्वन्तु। धन्यवादः।